वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवतमहापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं प्रथमं श्लोकं पठितवन्तः। अस्मिन् पाठे द्वितीयं श्लोकं पठिष्यामः। इदानीं शुकदेवमुनिं नमस्कुर्मः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। पदच्छेदः। यं प्रव्रजन्तम् अनुपेतम् अपेतकृत्यं द्वैपायनः विरहकातरः आजुहाव पुत्र इति तन्मयतया तरवः अभिनेदुः तं सर्वभूतहृदयं मुनिम् आनतः अस्मि। पदपरिचयः भावार्थः च। यम् इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य यद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। यं शुकदेवमुनिम् इति भावः। प्रव्रजन्तम् इति तकारान्तपुंलिङ्गस्य प्रव्रजत् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं सन्न्यासं स्वीकृत्य वनं गच्छन्तम् इति भावः। अनुपेतम् इति अकारान्तपुंलिङ्गस्य अनुपेत इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं यज्ञोपवीतसंस्काररहितम् इति भावः। अपेतकृत्यम् इति अकारान्तपुंलिङ्गस्य अपेतकृत्य इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं कृत्यशून्यम् इति भावः। द्वैपायनः इति अकारान्तपुंलिङ्गस्य द्वैपायन इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं महर्षिः व्यासः इति भावः। विरहकातरः इति अकारान्तपुंलिङ्गस्य विरहकातर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं विरहात् कातरः भीतः सन् इति भावः। आजुहाव इति आङ् उपसर्गपूर्वकस्य ह्वे स्पर्धायां शब्दे च इति परस्मैपदिनः धातोः लिट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् आहूतवान् इति भावः। पुत्र इति अकारान्तपुंलिङ्गस्य पुत्र इति शब्दस्य संबोधनप्रथमा विभक्तेः एकवचनान्तं रूपं हे पुत्र इति भावः। इति अव्ययम्। तन्मयतया इति आकारान्त स्त्रीलिङ्गस्य
तन्मयता इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं शुकरूपतया इति भावः। तरवः इति उकारान्त पुंलिङ्गस्य तरु इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं वृक्षाः इति भावः। अभिनेदुः इति अभि उपसर्गपूर्वकस्य नद अव्यक्ते शब्दे इति परस्मैपदिनः धातोः लिट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपं प्रत्युत्तरं दत्तवन्तः इति भावः। तम् इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य तद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं तं शुकदेवमुनिम् इति भावः। सर्वभूतहृदयम् इति अकारान्तपुंलिङ्गस्य सर्वभूतहृदय इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं सर्वभूतानां हृद् अयते योगबलेन मनः प्रविशति इति भावः। मुनिम् इति इकारान्तपुंलिङ्गस्य मुनि इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं शुकदेवम् इति भावः। आनतः इति अकारान्तपुंलिङ्गस्य आनत इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं प्रणतः इति भावः। अस्मि इति असभुवि इति परस्मैपदिनः धातोः लट् लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपम् अस्मि इति भावः। अन्वयः प्रव्रजन्तम् अनुपेतम् अपेतकृत्यं यं शुकदेवमुनिं विरहकातरः द्वैपायनः पुत्र इति आजुहाव तन्मयतया तरवः यम् अभिनेदुः तं सर्वभूतहृदयं मुनिम् आनतः अस्मि। भावार्थः यस्मिन् समये शुकदेवमुनेः यज्ञोपवीतसंस्कारः अपि न जातः तथा च यः वैदिककर्माणि सम्पादयितुम् अवसरम् अपि न प्राप्तवान् तं सन्न्यासं स्वीकर्तुम् एकाकिनम् एव गच्छन्तं दृष्ट्वा विरहेण व्यथितः महर्षिः व्यासः हे पुत्र त्वं कुत्र गच्छसि इत्येवं प्रकारेण कथयन् तम् आहूतवान्। तस्मिन् समये शुकदेवमुनेः आत्मनि विद्यमानत्वात् तस्य पक्षतः वृक्षाः प्रत्युत्तरं दत्तवन्तः। तं सर्वभूतहृदयस्वरूपं तत्त्वचिन्तनपरायणं शुकदेवमुनिम् अहं नमस्करोमि। भावप्रकाशः महर्षेः व्यासस्य पुत्रः शुकदेवमुनिः स्वभावतः ज्ञानी आसीत्। सः संसारस्य असारतां सम्यक्तया जानाति स्म। अत एव जन्मनः समनन्तरमेव यद्यपि तस्मिन् समये तस्य यज्ञोपवीतसंस्कारः अपि न जातः आसीत् तथापि सः सम्पूर्णकर्मणां परित्यागं कृत्वा संसारात् विरक्तः भूत्वा एकाकी एव वनं प्रति प्रस्थितः। तम् एकाकिनम् एव वनं प्रति गच्छन्तं दृष्ट्वा महर्षिः व्यासः हे पुत्र त्वं कुत्र गच्छसि इति कथयन् आह्वयन्नासीत्। तस्मिन् समये आत्मनि शुकदेवमुनिः
व्याप्तः अस्ति इति कारणेन शुकदेवरूपेण वृक्षाः तस्य पक्षतः व्यासमहर्षये प्रत्युत्तरं दत्तवन्तः। अर्थात् पितुः स्नेहरूपी बन्धनं दूरीकर्तुं शुकदेवमुनिः वृक्षरूपेण प्रत्युत्तरं दत्तवान्। तं सर्वभूतहृदयस्वरूपं तत्त्वचिन्तनपरायणं शुकदेवमुनिम् अहं नमस्करोमि। शुकदेवमुनेः तन्मयतायाः प्रतिपादनाय श्लोके सर्वभूतहृदयम् इति विशेषणं प्रदत्तं वर्तते। योगबलेन सर्वेषां प्राणिनाम् अन्तःकरणे प्रवेशकरणत्वात् शुकदेवमुनिः सर्वभूतहृदयः कथितः। आशंका: ननु प्रकृतिभावप्रकरणे दूराद्धूते च इति सूत्रेण दूरात् संबोधनं कर्तुं यत् वाक्यम् उच्चार्यते तस्मिन् वाक्ये यः टिसंज्ञकः शब्दः सः प्लुतसंज्ञकः भवति। अपि च प्लुतसंज्ञकस्य प्लुतप्रगृह्या अचि नित्यम् इति सूत्रेण नित्यं प्रकृतिभावः भवति। अर्थात् प्रकृतिभावे जाते सति कोऽपि अचसन्धिः न भवति। यथा आगच्छ कृष्ण अत्र गौश्चरति इत्यत्र कृष्ण अत्र इत्यत्र प्रकृतिभावे जाते सति सवर्णदीर्घसन्धिः नैव अभवत्। तथैव अस्मिन् श्लोके पुत्र इति इत्यत्र प्लुतत्वात् प्रकृतिभावः जातः। प्रकृतिभावे जाते सति पुत्रेति इत्यत्र गुणसन्धिः कथम् अभवत् इति चेत् उच्यते। समाधानं: प्रकृतिभावप्रकरणे एव अन्यत् सूत्रं वर्तते अप्लुतवदुपस्थिते इति। अनेन सूत्रेण संहितायाम् अवैदिके इति शब्दे परे प्लुतः अप्लुतवत् भवति। यथा सुमंगल इति इत्यत्र लकारात् परः अकारः प्लुतः अस्ति। अतः प्लुतप्रगृह्या अचि नित्यम् इति सूत्रेण प्रकृतिभावे प्राप्ते प्रकृतसूत्रेण अयं प्लुतस्वरः अप्लुतवत् कार्यं करोति। अतः संहितायाः विवक्षायाम् आद्गुणः इति सूत्रेण गुणे कृते सुमंगलेति इति एतादृशं रूपं सिद्ध्यति। तथैव पुत्र इति पुत्रेति इति प्रयोगः अपि सिद्ध्यति। एवमेव राम रामेति रामेति रमे रामे मनोरमे इत्यादिषु स्थलेषु अपि अवगन्तव्यम्। भावार्थ: जिस समय शुकदेव मुनि का यज्ञोपवीत संस्कार भी नहीं हुआ था तथा जिनको वैदिक कर्मों को करने का अवसर भी नहीं आया था, उनको संन्यास ग्रहण करने के उद्देश्य से अकेले ही वन जाते हुए देखकर विरह की व्यथा से व्याकुल महर्षि व्यास जी, हे पुत्र, तुम कहाँ जा रहे हो, यह कहकर पुकारने लगे। उस समय शुकदेव मुनि के अपने अंतःकरण में व्याप्त होने के कारण उनकी ओर से वृक्षों ने प्रत्युत्तर दिया। सभी प्राणियों के हृदय में निवास करने वाले उन तत्वचिंतन परायण शुकदेव मुनि को मैं नमस्कार करता हूँ। भाव प्रकाश: महर्षि व्यास के पुत्र शुकदेव मुनि स्वभावतः ज्ञानी थे। वे संसार की असारता को अच्छी तरह से जानते थे। इसीलिए जन्म लेने के पश्चात, जबकि उस समय उनका यज्ञोपवीत संस्कार भी नहीं हुआ था, फिर भी उन्होंने
संपूर्ण कर्मों का परित्याग करके संसार से विरक्त होकर अकेले ही वन जाने लगे। उनको अकेले ही वन जाते हुए देखकर महर्षि व्यास जी, हे पुत्र, तुम कहाँ जा रहे हो, यह कहकर पुकारने लगे। उस समय अंतःकरण में शुकदेव मुनि के व्याप्त होने के कारण शुकदेव के रूप में वृक्षों ने उनकी ओर से प्रत्युत्तर दिया, अर्थात पिता के स्नेह रूपी बंधन को दूर करने के लिए शुकदेव मुनि ने वृक्षों के रूप में प्रत्युत्तर दिया। सभी प्राणियों के हृदय में निवास करने वाले उन तत्वचिंतन परायण शुकदेव मुनि को मैं नमस्कार करता हूँ। शुकदेव मुनि की तन्मयता प्रतिपादन के लिए श्लोक में सर्वभूत हृदय विशेषण दिया गया है। योग बल से सभी प्राणियों के अंतःकरण में प्रवेश करने के कारण शुकदेव मुनि को सर्वभूत हृदय कहा गया है। अस्मिन् पाठे वयं द्वितीयं श्लोकं पठितवन्तः। अग्रिमे पाठे तृतीयं चतुर्थं च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।